श्री पंचमुखी हनुमत कवच श्री पार्वत्युवाच सदाशिववर स्वामी ज्ञानद प्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत् साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनं श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं कथं वाच्यं हनुमतः कवचं कल्पपादपं स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहं गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी अत एव महेशानि नो वाच्यं कवचं प्रिये श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहम् गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमं मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद दशा विद्या विशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते सहस्रार्जुन कस्यापि मन्त्रा येन्ये हनुमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेमयान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहं स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं कथ्यते शृणु साम्प्रतं कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगतीतले पठन्ति पाठयिष्यन्ति विप्रद्वेषपराः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यनमया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित् तत्तु
भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसंप्रदाय शुद्धानां दीक्षा मंत्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशि यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्रीशनैश्चरस्तोत्र विनियोगः ओम अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरानरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री गणपत्यथर्वशीर्षम् हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम्
अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणरिद्धम् एतत्तौ मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। सदाशिववरस्वामी ज्ञानदप्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत् साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनं श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं कथं वाच्यं हनुमतः कवचं कल्पपादपम् स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहं गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी अत एव महेशानि नो वाच्यं कवचं प्रिये। श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहं गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमम् मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते। श्रीराम तारको मन्त्रः
कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद दशाविद्याविशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते सहस्रार्जुन कस्यापि मन्त्रायेऽन्ये हनूमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेमयान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहं स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं कथ्यते शृणु साम्प्रतं कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगति तले पठन्ति पाठयिष्यन्ति विप्रद्वेषपराः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यनमया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित्तत्तु भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसम्प्रदाय शुद्धानां दीक्षा मन्त्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशी यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्रीशनैश्चरस्तोत्र विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय
नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रों तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तातम् अवपुरस्तातम् अवोत्तरात्तातम् अवदक्षिणात्तातम् अवचोर्ध्वात्तातम् अवाधरात्तातम् सर्वतो मां पाहि पाहि समन्तातम्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं
रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। सदाशिववरस्वामी ज्ञानदप्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत् साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनम् श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं कथं वाच्यं हनुमतः कवचं कल्पपादपं स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहम् गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी अत एव महेशानि नो वाच्यं कवचं प्रिये। श्रीपार्वत्युवाच वदान्यस्य वचो नेदं नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहं गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमं मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते। श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद दशाविद्या विशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते सहस्रार्जुन कस्यापि मंत्रा येन्ये हनुमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेमयान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहं स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं। श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं कथ्यते शृणु साम्प्रतं कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले ते शिष्यसंग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगति तले पठन्ति पाठयिष्यन्ति
विप्रद्वेषपरः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यनमया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित् तत्तु भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसम्प्रदाय शुद्धानां दीक्षा मन्त्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशि यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्रीशनैश्चरस्तोत्र विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरानरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रों तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री
गणपत्यथर्वशीर्षम् हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोमा गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। सदाशिववरस्वामी ज्ञानदप्रियकारकः कवचादिमया सर्वं देवानां संस्कृतं प्रिय इदानीं श्रोतुमिच्छामि कवचं करुणानिधे वायुसूनोर्वरं येन नान्यदन्वेषितं भवेत् साधकानां च सर्वस्वं हनुमत्प्रीतिवर्धनम् श्रीशिव उवाच देवेशि दीर्घनयने दीक्षादीप्तकलेवरे मां पृच्छसि वरारोहे न कस्यापि मयोदितं कथं वाच्यं हनुमतः कवचं कल्पपादपम् स्त्रीरूपा त्वमिदं नाना कूटमण्डितविग्रहम् गह्वरं गुरुगम्यं च यत्र कुत्र वदिष्यसि तेन प्रत्युत पापानि जायन्ते गजगामिनी अत एव महेशानि नो वाच्यं कवचं प्रिये
श्रीपार्वत्युवाच वदान्यस्य वचो नेद नादेयं जगतीतले स्वं वदान्यावधिः प्राण नाथो मे प्रियकृत् सदा मह्यं च किं न दत्तं ते तदिदानीं वदाम्यहं गणपं शाक्तसौरे च शैवं वैष्णवमुत्तमं मन्त्रयन्त्रादिजालं हि मह्यं सामान्यत्वत्स्वया दत्तं विशेषतो यद्यत् तत्सर्वं कथयामि ते। श्रीराम तारको मन्त्रः कोदण्डस्यापि मे प्रियः नृहरेः सामराजो हि कालिकाद्यः प्रियं वद दशाविद्या विशेषेण षोडशी मन्त्रनायिकाः दक्षिणामूर्तिसंज्ञान्यो मन्त्रराजो धरापते सहस्रार्जुन कस्यापि मन्त्रायेऽन्ये हनोमतः ये ते यदेया देवेश तेऽपि मह्यं समर्पिताः किं बहुक्तेन गिरिश प्रेमयान्त्रितचेतसा अर्धाङ्गमपि मह्यं ते दत्तं किं ते वदाम्यहं स्त्रीरूपं मम जीवेश पूर्वं तो न विचारितं। श्रीशिव उवाच सत्यं सत्यं वरारोहे सर्वं दत्तं मया तव परं तु गिरिजे तुभ्यं कथ्यते शृणु साम्प्रतं कलौ पाखण्डबहुला नानावेषधरा नराः ज्ञानहीना लुब्धकाश्च वर्णाश्रमबहिष्कृताः वैष्णवत्वेन विख्याताः शैवत्वेन वरानन शाक्तत्वेन च देवेशी सारत्वेनेतरिः जनाः गाणपत्येन गिरिजे शास्त्रज्ञानबहिष्कृताः गुरुत्वेन समाख्याता विचरिष्यन्ति भूतले ते शिष्यसङ्ग्रहं कर्तुम् उद्युक्त्वा यत्र कुत्रचित् मन्त्राद्युच्चारेण तेषां नास्ति सामर्थ्यमम्बिके तच्छिष्याणां च गिरिजे तथापि जगतीतले पठन्ति पाठयिष्यन्ति विप्रद्वेषपराः सदा द्विजद्वेषपराणां हि नरके पतनं ध्रुवम् प्रकृतिं वच्मि गिरिजे यनमया पूर्वमीरितं नानारूपमिदं नाना कूटमण्डितविग्रहं तत्रोत्तरं महेशाने शृणुयतनेन साम्प्रतं तुभ्यं मया यदा देवी वक्तव्यं कवचं शुभं नानाकूटमयं पश्चात् त्वयापि प्रेमतः प्रियं वक्तव्यं कत्रचित्तत्तु भुवने विचरिष्यति विश्वान्तः पातिनां भद्रे यदि पुण्यवतां सतां सतसम्प्रदाय शुद्धानां दीक्षा मन्त्रवतां प्रिये ब्राह्मणाः क्षत्रिया वैश्या विशेषेण वरानने उच्चारणे समर्थानां शास्त्रनिष्ठावतां सदा हस्तागतं भवेद् भद्रे तदा ते पुण्यमुत्तमम् अन्यथा शूद्रजातीनां पूर्वोक्तानां महेश्वरी मुखशुद्धिविहीनानां दम्भिकानां सुरेश्वरी यदा हस्तगतं तत्स्यात् तदा पापं महत्तव तस्माद्विचार्य देवेशी यदि कारिणमम्बिके वक्तव्यमनात्र सन्देहो यन्यथा निरयं व्रजेत् किं कर्तव्यं मया तुभ्यम् उच्यते प्रेमतः प्रिये त्वयापीदं विशेषेण गोपनीयं स्वयोनिवत् श्रीशनैश्चरस्तोत्र विनियोगः ॐ अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः
शनैश्चरो देवता त्रिष्टुप्छन्दः शनैश्चर प्रीत्यर्थे जपे विनियोगः। दशरथ उवाच कोणोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः। नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलेर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयं भूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिज्ञजुगुसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तातम् अवपुरस्तातम् अवोत्तरात्तातम् अवदक्षिणात्तातम् अवचोर्ध्वात्तातम् अवाधरात्तातम् सर्वतो मां पाहि पाहि समन्तातम्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरोमां गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः
अर्धेन्दुलसितं तारेण रिद्धम् एतत्तौमनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निश्चितगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पा कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।